नमस्ते भवानी। Can start. Unmute one. Are you here? Are you able to hear me, Bhagini? Okay. Hari Om. Om Shri Gurubhyo Namaha. Om Shri Paramatmane Namaha. Atha Pratamodhyayah. Arjuna Vishada Yogaha. Dhritarashtra Uvacha. Dharma Kshetre Kurukshetre. समवेतायुयुत्तमः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैताम् पाण्डुपुत्राणाम् आचार्य महतिं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैप्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदस्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितुं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितुम् अन्येषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य तञ्जनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादौ विनोद्योचैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मधुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलस्तः देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराडश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः
ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम् य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्त्वा हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालास्तम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा हिनस्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथन्न ज्ञेयमस्माभिः पापादस्मान्नवर्तितुम् कथन्न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मास्तनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानां कुलस्य च
पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जाति धर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो बत महत्पापम् कर्तुव्यवसिता वयम् यद्राजसुखलोभेन हन्तुं स्वजन मुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ तत्सत्। Excellent, Bhagini. Nice recitation. Few clarifications, Bhagini. 8th shloka, 8th or 9th. Anye cha, that shloka, first pada, repeat, Bhagini. अन्ये च बहवः शूरा. Now correct. Before you recited Bahavaha Shuraha. That's why I asked. Okay, correct. And 10th shloka, second pada and fourth pada. Balam bhishmabhirakshitum. Rakshitam, Bhagini. Rakshitam. In the fourth pada also, Rakshitam. Balam bhimabhirakshitam. Yeah, you recited Rakshitum. Yeah, correct it in script. And 13th shloka, second pada. Panavanaka gomukhaha. Yeah, okay, correct. I wrote maybe some mistake, but okay. Then 17th, third shloka, Bhagini. Kasyascha parameshwasaha. Third pada. Dhrishtadyumno Yeah. viratascha. When any pada starts with Mahaprana or any shloka starts with Mahaprana, recite that Mahaprana correctly. Here, that missing Mahaprana sound. Dhr. Dhr. Same thing, somewhere one shloka starts with Bha. That Mahaprana also you missed. Bhishma Drona Pramukataha. 25th. Bhi. So when shloka starts with Mahaprana, carefully recite. This is for competition purpose. Whenever you recite, each and every letter they see. So, and endings also, Bhagini, like Janardana, one minute. Recite 44th shloka, second pada. Manushanam Janardana. Don't elongate. Hrasva, Janardana. End with Hrasva only. Okay. Manushanam Janardana. Now, before also you recited, but previous you elongated both Janardana and Bhavati Ityanu. Then we note it as a mistake in competitions.
Anyhow, Okay. you are attending Dhyana Shloka competition, so that's why I am telling Okay, to madam. all devotees. And 26th shloka, first pada Bhagini. तत्र पश्य स्थितान् पार्थः. Okay. Half takara is and half takara and sakara combination. So that ta sound should be heard clearly. Now, okay. In the flow, you may miss that takara sound. तत्रापित. Tatra pashyat sthitan partha. The ta sound should be heard clearly. Okay, madam. And 20th shloka, third pada Bhagini. 20th. Third pada. ऋषिकेशं तदा वाक्यम्. 23rd pada. 20 third pada. Shastra Sampate before. Third pada. प्रवृत्ते शस्त्र संपाते. Now correct. Before you missed that ekara sound. Pravritte ye sound. Okay. Wherever dirghas comes, etvam, aitvam clearly recite. And Mahapranas also. 35th second pada Bhagini. Nathopi madhusudana. Here Gna, that Gha, half Gha also Mahaprana. Okay. Here also beginning. So you are missing that Mahaprana. Okay. In the flow we miss, even we also did the same mistakes before, previously. Okay. And 42nd second pada Bhagini. Kulagnanam kulasya cha. Kulaghna Nam. Second Na is Takara ending. Tavargaha. So while you are reciting Kulagnana, that we are hearing Ana sound. Tavargaha Na sound. So Kulagnanam, tip of the tongue. Kulagnanam. Can you repeat? Na, not Ana. Okay. These are minor mistakes, Bhagni. For competition purpose, for one-to-one purpose only, we have to see the each and every minute correction. We have to correct minute correction. How we should pronounce it? Kulagnanam. Kulagnanam na. Tavargahana. Tatta dadhana. Not tatta dadhana. Ana, not ana. Okay. Kulagnanam kulasya cha. And here 44nd pada Manushyanam. See the difference. Kulagnanam Manushyanam. That na should be soft. Here the na should be somewhat hard. Na, like that. Na. Narmada. That na. Narmada Namrata. Na. Okay. So these are so very minute mistakes. If you correct all these things, if you practice each letter with correct pronunciation, then it will be appreciated. Okay. ధన్యవాదాలు భగిని. ధన్యవాదాలు. నమస్తే మహోదయ. నమస్తే భగిని. ఆరంభం కుర్మः. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీతా అథ ప్రథమోऽధ్యాయः. అర్జున విషాదయోగः. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. పశ్యైతాం పాండుపుత్రాణాం ఆచార్యమహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ
तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुचित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागवमस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दः सुमुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यैशङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिच्छापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कभिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ समवेतान् कुरूनिति तत्रापश्यत्
तत्रापश्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा स्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं तव स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् तच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगास्तु कानि च स इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनः सदा तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किन्नु महीकृते निहत्य धार्तराष्ट्रान्नः कापीति स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतालाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् बान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यत्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथन्न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषाम् लुप्तपिण्डोदकक्रियाः दोषैरेथैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुव्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः
ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। सर्वं कृष्णार्पणमस्तु। Dhanyawada Mahodaya. Excellent recitation, Mahodaya. Thank you, Just Guru. few clarifications and few suggestions, Mahodaya. Please accept. Sure, definitely. Yeah. Beginning, here and there, I missed, I didn't hear Anuswara sounds, Mahodaya. For example, third shloka, first pada. पश्यैतां पाण्डुपुत्राणां Third pada, Mahodaya. व्यूढान् द्रुपदपुत्रेण Okay. There Anuswara is there, that Mahaprana is missing. Yudhan. Yudha. Dha is Mahaprana. Yudha. Yudhan. And later you repeated, you only corrected here and there. So, and one more observation, when the pada begins with Mahaprana, you stress a little more, like भवान् भीष्मस्तकः। and in one more previous letter also 34 bhavati tyanu shushruma, there also you missed Mahaprana. Give little more stress, then we can hear that bha sound. And whenever the combination is there, Mahaprana is followed by Alpaprana and Mahaprana is preceded by Alpaprana, you are giving little more stress to the next letter or previous letter. But with control, we can recite Mahaprana as Mahaprana and little the Alpaprana as Alpaprana. For example, I noted that also. Yeah. पिता सर्वान् बन्धूनवस्थितान् Maybe yes, Mahodaya. Sorry. 27. And Dvitwas Mahodaya. 20 shloka, first pada. प्रवृत्ते तत्रपासं First pada, Mahodaya. First pada. And beginning. अथ व्यवस्थितान् दृष्ट्वा There also combination of few Mahapranas are there and one Dvitva also there. So Athau, U sound should be heard clearly. Athau Vyavasthitan, that Mahaprana also. In competition, we see all these corrections, Mahodaya. Each letter should be heard clearly and each Mahaprana also should be pronounced correctly. And 10th shloka, first pada, Mahodaya. अपर्याप्तं तदस्माकं That pa sound, half pa sound. Before missed that pa sound. Next you recited paryaptam, that correctly. Aparyaptam, aparyaptan, and next Anuswara also there. All the combination we have to see. Not to miss any grammatical rule. And 14th shloka, fourth pada, Mahodaya. दिव्यौ शङ्खौ प्रधत्मतुः Before Divyau, that Aukara sound missed, Mahodaya. Now you recited correctly. दिव्यौ वा Divyau, that Aukara sound missed. Maybe in the flow we miss Dirghas and all. And 24th, fourth pada, Mahodaya. स्थापयित्वा रथोत्तमं That tha Mahaprana, sthapayitva rathottamam.
That Mahaprana Yeah. sound missed, Mahodaya. Same thing in 34th also, second pada and fourth pada. आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनः तथा That tha also should be heard clearly. And now, before you recited correctly, I think, now pitaraf, visarga, when visarga is followed by pa, that visarga should पितरः be पुत्रः pronounced as if. You missed, now you missed, before you recited correctly. And that matulash, that visarga also should be recited as shakara. Visarga is Yeah. followed by shakara, so ish. Each letter, because if we mispronounce anything, the meaning changes. That's why correctly we have to pronounce. Maybe you know the effect of mantras and shlokas. So for that purpose, Kamakshi Bhagini introduced this one-to-one session. So with correct pronunciation, we have to recite Bhagavad Gita also. This is the beginning. Maybe slowly after few chapters, you will get, you will recite correctly. निश्चयेन फॉलो करोमि भगिनि Mahodaya? निश्चयेन करोमि संस्कृतं जानामि पठितवान् कोविदः सः पठितवान् पर्यन्तं Oh, okay, पठितवान् Uttamam, Mahodaya, Uttamam. अतः आगच्छति परन्तु वेगेन सम्भाषणं करोति और पठति चेत् मिस्टेक् अभ्यासं महोदय अभ्यासेन वयं करणीयमेव सम्भाषितुं शक्यते. आम् And that 42nd shloka, second pada, Mahodaya. कुलघ्नानां कुलस्य च That gha, half gha sound, Mahaprana. Kulagnanam gha. And 44 fourth pada, there, this I said, bhavati. When the pada begins with Mahaprana, bhavati tiyanu shuruma. And 47 fourth pada, Mahodaya. विसृज्य सशरं चापम् शोकसंविघ्नमानस Anuswara, Mahodaya. Anuswara. Anuswara. You missed Anuswara. Savigna. Savigna. That Anuswara. Bindu. Next letter is followed by Vakara. So, Savigna. Same thing in Shri Krishna Arjuna, Savvade. There also, Savvade. If you follow all these corrections, then it will be a very excellent recitation. You are ready to, you will be ready to the C1 competition also, chapter 1 competition. Competition time not there. Oh, okay. It will be fun, Mahodaya. It's not about winning or defeating. No, not for that. Suddenly, if you ask for some sloka and all, that continuity will not be perfect. So, for that is also training, Mahodaya. That also we train like. Dhanyawad. We don't suddenly ask. We prepare you when you come like a one-to-one. Your turn comes, then we ask. Join for first competition, Mahodaya. You can take your time. Slowly, maybe after 5 minutes also you can recite. No problem. Okay, Uttama. Abhinandanani. Dhanyawad, Mahodaya. Yes, Harini. Namaste, Bhagini. Namaste. ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव
किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं जमूं व्यूढान् त्रिपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोतम नायका मम सैन्यस्य सैन्यार्थन्तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेदेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महत्ति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काशश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चात्पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खं दध्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे
योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धेः प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च तयिमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभो बहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथन्न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रतुष्यन्ति कुलस्त्रियः स्त्रीषु तुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानाकुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन
नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो बद महत्पापं कर्तुव्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसौविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः Uttamam Harini. Very good. Excellent recitation. Thank you. Even I have observed you in class also, you recite nicely. Thank you. Maybe mother or mother-in-law, Sharda. Mother. So I can hear. And kids, how are they? Okay. Thank you. Nice recitation. And you have followed previous corrections also. Yes. That Kulakhnana, you recited. Yes, Bhagini. Very, and few clarifications, and I give few suggestions also. Yeah. Okay. Yeah. First one, 7th shloka, first pada. अस्माकन्तु विशिष्टाये Okay, that is alpa prana only. But in flow, if we recite slightly mahaprana sound is coming. So carefully recite. Vishishtaye ta. So, alpa prana sound only should be heard. Okay. And 9th shloka, second pada. मदर्थे त्यक्तजीविताः That also in flow. Madarthe. Okay. And 10th shloka, third pada. पर्याप्तं त्विदमे देशाम् Dakara sound is coming. Vidame tesham. Okay. In 10th shloka and in 45th first pada. There also I heard Dakara sound. अहो बत महत्पापम् Aho bata. There, that ka also da sound previously. Okay. That you take care. And 12th shloka, third pada. This is not correction. Actually, most people do this mistake. Okay. Inadyotchaihi, they recite Mahaprana, but you recited Alpa Prana with very good pronunciation. Thank you. This is appreciation. 14th second pada. महत्तिस्यन्दने स्थितौ There, for Sya, you have to give Dvitvam, not for Takara. Mahatisyandan. Okay. Mahatti, after T, Mahatis, that sound. महत्तिस्यन्दने स्थितौ Mahatis. Okay. You are starting in T itself. Okay. So you are stressing on T. That Okay, T should be Alpa Prana. Okay. Mahatisyandane sthitau. Okay. And 16th. First pada. 16th first pada. अनन्तविजयं राजा There, for doubt, I heard Nakara. That Bindu, I heard a Nakara sound. That's why I asked. Okay. Wherever Bindu comes, if Anuswara is there, recite that Anuswara. Otherwise, you close your lips. Then we don't hear extra sound. Ananta Vijayam Raja. We don't hear. And wherever the pada ends with Makara, there also you close your lips. Like that sound will be heard even though for few seconds also. When you stop, then also.
Otherwise, we hear only bindu sound. And 35 second pada. Gnatopi Madhusudana. There also gha mahaprana, half gha. Gnatopi madhusudana. Okay. Most people do this mistake. Madhu to for sudana, that da also they give mahaprana. With Okay. voice control, Gnatopi madhusudana. These are all for competition purpose. Okay, Bhagini. Remember all these and practice. And you are going to rock in competition. 18th shloka. 18th shloka I missed. 18th, 4th pada. Shankantadhmuh prithak prithak. Dirgha is there. Shankhan. Shankhan. Okay. Because you know Sanskrit. A little. Just now I'm learning, Bhagini. Okay. Quickly learn and Okay. practice many times also. Because here it is Kashyaha, Shikandi. They are also used all these Shankas. So that is plural. So Okay. Shankhan is plural. Sure. If you don't recite Dirgha, then it will be singular. Okay. So the meaning changes, total meaning changes. So check it before going to practice, check the script. Okay, Bhagini. Even in PDF, there may be mistakes here and there. Teacher Bhagini will be corrected while reciting shlokas. Okay. You note all those corrections also. Write script correctly. Okay. Then no mistakes will come. Okay. And 22nd, second pada. Yodhukamanavasthitan. Give little more stress. That is Samyuktaksharam. First letter is Alpa Pranam and followed by Mahaprana. So Yodhu. Yodhukamanavasthitan. Okay. Little more stress. Yodhukamanavasthitan. Yodhu. Dhu. Yodhu. Half Yod and Mahaprana Dhu. Okay. Yodhu. Yodhukamanavasthitan. Okay, Bhagini. In same thing, 23rd, 4th pada. Yuddhe priyachikirshavaha. Again recite. Yuddhe priyachikirshavaha. Correct. There is no visarga. You are reciting Yuddhef. No fa sound. There is no visarga, so no need to recite that anuswara. Okay. Yuddhe priyachikirshavaha. Okay. When visarga is followed by pakara, then only you have to recite if sound. Okay. Okay, Bhagini. And note it or you write something. Yeah, No okay. anuswara. Then only you will remember. Otherwise, we forget every time. 26th first pada. Tatra pashya sthitan parthaha. There also that takara sound should be heard clearly. Okay. Now recite with correction. Tatra pashya sthitan parthaha. Tatra pashyat it. When we see your lips, then she is reciting that ta also correctly. Tatra pashyat sthitan parthaha. Repeat. Tatra pashyat sthitan parthaha. You take few seconds. Then that ta sound also will be heard clearly. Okay. Make note there also. Okay. And 33rd pada. Nacha shaknomyavasthatum. Now correct. Before you recited nachash. Okay. Issue sound. Extra issue sound came. Okay. But here 31 third pada. There you have to recite nacha shreyonu. There it comes, but not in only
not in, this is Samyuktaksharam, that is not Samyuktaksharam. Okay. Naja Shaknomi Avasthat. 45, did I say 45? 45 first pada. Aho Batamahat Papam. Yeah, that Dakara sound, I already told. Okay. Remember all these corrections and recite with correct PDF. Listen Yeah, to the okay. book and because in Tamil you will miss that takara da Yes, sound, yes. so that you overcome. Okay, Bhagini. Ka ga sound also. You Okay. didn't do that, but maybe. Okay. Very good, nice. Thank you, Bhagini. Say hi to kids. Sure, Bhagini. Dhanyawad. Dhanyawad, Bhagini. Yeah, dhanyawad. If you want to listen, okay. Otherwise, you can leave. Yeah, okay. Thank you, Bhagini. Kavita Bhagini, switch on your video, Bhagini. Yeah. Yes, Bhagini. Start. Thank you, Bhagini. Om Shri Paramatmane Namaha. Srimad-Bhagavad-Gita अथ प्रथमोऽध्यायः अर्जुन विषाद योगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणामाचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य सन्न्याथन् तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योश्चैः शङ्खं दद्मः प्रतापवान् ततः शङ्खश्च बेभेर्यश्च पणवानकगोमुखाः सहशैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः
धृष्टद्युम्नो विराटश्च सात्यकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वाशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्य स्थितान् पार्थः पितॄन्नथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च तयिमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदनः अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथन्न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन
कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैर्हेतः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां च नार्दन नरके नियतव्यासः भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुव्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः सम्पूर्णम्. ధన్యవాదం బన్నీ. Nice recitation. You only corrected in many places. Intentionally. Yes, it happens, but very good. You tried your best. Few suggestions, Bhagini, quickly, because we have to close the session in 1 minute. Okay. Here and there, you have given extra dirghas. I will tell the shloka number, you note it. That I can't tell, okay. Recite the third shloka, second pada, Bhagini. Okay. Third shloka. आचार्य महतीं च मूं. Before you missed that ing anuswara sound. Okay. Anuswara sound. And fifth shloka, second pada, Bhagini. काशीराजश्च वीर्यवान्. One, that va sound recite correctly. Slightly ma sound came. And next also you corrected. Braviti me, you recited Brahmiti me. Again you corrected Braviti me. Va pronunciation corrected. And fifth shloka, 15th shloka, third pada. Poundran dadmau. Dadmau. That half dha is Mahaprana. That also should be heard. Dadmau. Poundran dadmau. There is no visarga. Poundran dadmau. Poundran dadmau. Dha. Half dha is Mahaprana. Dadmau. Poundran dad. Practice. Listen to the class teacher's video and practice. Dad. Second half dha is Mahaprana. Okay, begin. Practice it will come. Okay. And 18th second pada. 18th. Second. Sarvasha prithivipate. You given dirgha before. Sarva.
Va I dirgham. full tension only. Last you one. Be cool and recite that. Correct it. Note, make a note there. No dirgha. Okay, but And 28th first line, full line Bagni. 20. Radha Bagni, one minute, maybe 1 minute we will complete Bagni. कृपया परया विष्टः विषीदन्निदमब्रवीत्. Vishtaha, that ta is alpa prana. Now you recited correctly. Maybe in the flow it will come as Mahaprana. So with carefully recite that. And Vishidannida Mabravit, now also you recited correctly. Before that bra you recited as Mahaprana. Mabravit, there is only Dvitvam, it's not Mahaprana. Remember that. And 43rd pada. 40, third pada. उत्साद्यन्ते चाति 40, धर्माः. 40. Dharme nashte. धर्मे नस्ते कुलं कृत्स्नम्. You corrected kritsnam, but while correcting that, you recited kulam as kulam. This is first la, Lakshmi la. कुलं कृष्णम्. Kulang, and kulang, ing sound also. कुलं कृष्णम्. 31 third pada Bagni. 30. निमित् third pada. Third न च श्रेयोनुपश्यामि. First you recited correctly that nachash. It is Dvitvam, Samyuktaksham. So nachash shreyonu pashyam. That ish sound should be heard clearly. Nachash shreyonu. न च श्रेयोनुपश्यामि. Yeah, note it. And 41 first pada. अधर्माभिभवात् कृष्ण. Bhavat dirghamasti. That dirgham also should be heard clearly. भवात् कृष्ण. Kri, not Krishna. कृष्ण. That practice. 43 first pada. दोषैरेतः कुलग्नानाम्. There you make a note, recite carefully because you have difficulty in reciting that word. Doshairetaiः. रेतैः. Repeat. दोषैरेतैः. Doshairetaiः. You are reciting doshairetaiः. Okay. दोषैरेतैः. Now correct. Practice. 43 third pada. 44 third pada. नरके नियतौ वासः. Before you recited as Vyasaha. See, the meaning changes. Vasaha, that is Vasaha. At 45 fourth pada. हन्तुं स्वजनमुद्यताः. Hantum. You recited hamtum. There is anuswara. Because that bindu becomes in hantum. हन्तुं स्वजनमुद्यताः. Follow this, correct all these correction, follow with correct pronunciation. Very good. You can improve. But don't get tensed. Slowly, carefully recite. Okay. Dhanyawad. ధన్యవాదాలు. Yes, Bhagini. Dhanyawad, Bhagini. Radha Bhagini. Sorry, 5 minutes extra I have taken.